इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। केन्द्रीय मन्त्रिमण्डलेन नगरपरिवहनं वर्धयितुं पुणे मेट्रो रेल इत्यस्य 3,30,000,000,000 द्वितीयचरणीयविस्ताराय स्वीकृतिः प्रदत्ता। भारतीयान्तरिक्षयात्री शुभांशु शुक्लः एक्सियोम् 4 इत्यभियानाय यानारूढो अजायत्। राकेशशर्मणः अनन्तरं 4 दशकेषु अन्तरिक्षं प्रति गच्छन् प्रथमः भारतीयश्च अभवत्। राष्ट्रपतिः द्रौपदी मुर्मुः भारताय अन्तरिक्षीय नूतनसोपानस्य उद्घाटनाय कैप्टन शुक्लम् अभिनन्दितवती। प्रधानमन्त्री नरेन्द्र मोदी च अवदत् यत् सः 40,000,000,000 आशाम् आकाङ्क्षाञ्च वहतीति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य नवदेहलीनगरे द इमर्जेन्सी डायरीज इयर्स दैट फोर्ज्ड अ लीडर इति पुस्तकस्य विमोचनं कृतवान्। अपि च अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्पः अमेरिकादेशस्य वायुसेनायाः आक्रमणे ईरानदेशस्य परमाणुकेन्द्रस्य विनाशः न अभवदिति कथनं निराकृतवान्। अथ वार्ताः विस्तरेण। पुणे मेट्रो रेल परियोजनायाः द्वितीयचरणस्य विस्तारार्थं सर्वकारेण निर्णयः कृतः, यस्य मूल्यं 6,600,000,000 प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां केन्द्रीय प्रमुखमन्त्रिसभायाः निर्णयविषयिकं सारसन्देशं यच्छन् सूचना प्रसारणमन्त्री अश्विनी वैष्णवः अवदत् यत् अस्यां योजनायां 13 स्थानकैः सह पादोन 13 किलोमीटरात्मिका अतिरिक्तदीर्घता योजयिष्यते। पुणे मेट्रो को लगातार एक के बाद एक प्रोजेक्ट से अपग्रेड किया जा रहा है। अभी करीब 33 किलोमीटर ऑपरेशनल है पुणे मेट्रो और 33 किलोमीटर और इसका कंस्ट्रक्शन चल रहा है। आज लाइन 2 इसका 3,626 करोड़ रुपीस के आउटले से इसका एक्सटेंशन अप्रूव हुआ। इससे 12.75 किलोमीटर और ऐड होंगे और 13 मोर स्टेशंस विल बी एडेड। सिटी के जो बहुत फास्ट ग्रोइंग सबर्ब्स है ईस्ट और वेस्ट में, वो सब इससे कनेक्ट होंगे। बहुत सारे IT हब्स हैं, एकेडमिक एरियाज और रेजिडेंशियल एरियाज हैं, जिसको इसका बेनिफिट मिलेगा। भारतीयः अन्तरिक्षयात्री शुभांशु शुक्लः अद्य एक्सियोम् 4 इत्यभियानेन अन्तरिक्षं प्रस्थितवान्। अवसरोऽयं देशाय ऐतिहासिकमहत्वधायी वर्तते। राकेशशर्मणः अनन्तरं शुक्लः 4 दशकेषु प्रथमः भारतीयः अस्ति यः अन्तरिक्षं प्रविशति। अद्य भारतीय मानक समयानुसारम् अपराह्ने 1:12 संयुक्तराज्यामेरिकादेशस्य फ्लोरिडा नगरस्य केनेडी स्पेस केन्द्रात् एतत् प्रक्षेपणम् अभवत्। एक्सियोम् मिशन इत्यस्य नेतृत्वम् अमेरिकादेशस्य कमाण्डर पेगी विल्सन इत्येषः करोति, यत्र भारतीय वायुसेनायाः ग्रुप कैप्टन शुभांशु शुक्लः मिशन पायलट इति रूपेण हंगेरियन अंतरिक्षयात्री टिबोर कापू, पोलिश अंतरिक्षयात्री स्लावोस उज्वान्स्की विस्निव्स्की च अभियानस्यास्य विशेषज्ञरूपेण सन्ति। भारतीय अंतरिक्ष अनुसंधान संघटनम् अवदत् यत् एक्सियोम् 4 इति श्वः सायं 4:30 अन्ताराष्ट्रिय अंतरिक्षस्थानकेन सह सम्पर्कं करिष्यति। ग्रुप कैप्टन शुक्लः अंतरिक्षात् सन्देशं प्रेषितवान् यत् एषा अद्भुत यात्रा अस्ति। सः अवदत् यत् एषा यात्रा अन्ताराष्ट्रिय अंतरिक्ष केन्द्रस्य आरम्भः नास्ति, अपितु भारतस्य मानव अंतरिक्ष कार्यक्रमस्य आरम्भः अस्ति इति। ग्रुप कैप्टन शुक्लः जय हिंद जय भारत इति उक्त्वा प्रत्येकं भारतीयः तस्य भागः भवितुं च आमन्त्रयत्। नमस्कार मेरे प्यारे देशवासियों, व्हाट अ राइड। 40 साल बाद हम वापस अंतरिक्ष में पहुंच गए हैं और कमाल की राइड थी। इस समय हम 7.5 किलोमीटर प्रति सेकंड की रफ्तार से पृथ्वी के चारों तरफ घूम रहे हैं और मेरे कंधे पे मेरे साथ मेरा तिरंगा है, जो मुझे बता रहा है कि नहीं हूँ, मैं आप सबके साथ हूँ। ये मेरी इंटरनेशनल स्पेस स्टेशन तक की जर्नी की शुरुआत नहीं है, ये भारत के ह्यूमन स्पेस प्रोग्राम की शुरुआत है और मैं चाहता हूं कि आप सभी देशवासी इस यात्रा का हिस्सा बने। आपका भी सीना दिल से चौड़ा होना चाहिए, आप भी उतना ही एक्साइटमेंट दिखाइए। आइए हम सब मिलकर भारत की इस ह्यूमन स्पेस प्रोग्राम की जर्नी की शुरुआत करें। जय हिंद, जय भारत।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। कैप्टन शुभांशु शुक्लः अन्ताराष्ट्रिय अन्तरिक्षस्थानके स्वस्याभियाने 7 विशिष्टानि सूक्ष्मगुरुत्वीय च प्रयोगाणि करिष्यति। ग्रुप कैप्टन शुक्लाय अवसरोऽयं भारतीय वायुसेनायाः विंग कमांडर राकेश शर्मणः अनुकरणात्मकं भविष्यति, यः सोवियत इंटर कोस्मोस कार्यक्रमस्य भागत्वेन 84-ऊनविंशतितमवर्षस्य 3 एप्रिलेति दिनाङ्के सोयूज T-11 इत्यस्मिन् उड्डीयत। शर्मावर्यः सॉल्यूट 7 इति अन्तरिक्षस्थानके 7 दिनानि अन्तरिक्षे व्यतीतवान् आसीत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मू इत्येषा अकथयत् यत् ग्रुप कैप्टन शुभांशु शुक्लः भारताय अन्तरिक्षस्य नूतनं सोपानम् उद्घाटयन् इति मत्वा आराष्ट्रं नक्षत्राणां यात्रायै गर्वोत्साहाभ्यां भरितमस्ति। सामाजिक प्रसारमाध्यमे राष्ट्रपतिः मुर्मुः अवदत् यत् ग्रुप कैप्टन शुक्लः तस्य सहान्तरिक्षयात्रिणश्च वस्तुतः वसुधैव कुटुम्बकमिति सिद्धीकृतवन्तः। सा अभियानस्य सफलतायै शुभाशयाः प्रेषितवती। प्रधानमन्त्री नरेन्द्र मोदी सामाजिक प्रसारमाध्यमेन अन्तरिक्षाभियानाय सफल प्रक्षेपणस्य स्वागतम् अकरोत्। श्री मोदी अवदत् यत् भारतीयान्तरिक्षयात्री ग्रुप कैप्टन शुभांशु शुक्लः अन्ताराष्ट्रिय अन्तरिक्ष केन्द्रं प्रति गन्ता प्रथमः भारतीयः भवन्नस्तीति। प्रधानमन्त्री अवदत् यत् ग्रुप कैप्टन शुक्लः 40-अधिकैकशतकोटि भारतीयानां सुहांशयाः आशाः अभिलाषाश्च वहति। केन्द्रीय अंतरिक्ष राज्यमन्त्री डॉक्टर जितेन्द्र सिंहः नवदेहल्यां माध्यमैः सह वार्तालापं कुर्वन् अवदत् यत् शुभांशु शुक्लः अस्य सम्पूर्णस्य अभियानस्य महत्वपूर्णः घटकः भविष्यति। India is no longer a follower. It is actually an equal partner. And let me also put it on record that Shubhanshu Shukla, the Indian member of the crew, is going to be the most crucial component of this entire mission, which is going to last about 2 weeks or so, because he's the pilot and he's going to perform 7 exclusive experiments which have been designed by India, which have been, the kits have been provided by India. केन्द्रीय गृहमन्त्री अमित शाहः अद्य नवदेहली नगरे द इमर्जेन्सी डायरीज इयर्स दैट फोर्ज्ड अ लीडर इति पुस्तकस्य विमोचनं कृतवान्। अस्मिन् पुस्तके आपातकालमिति विरुध्य युद्धे तत्कालीनस्य राष्ट्रिय स्वयंसेवक संघस्य प्रचारकयुवकत्वेन प्रधानमन्त्रिणः नरेन्द्र मोदीवर्यस्य सम्मोहकं चरित्रं निरूपितमस्ति। अस्मिन् पुस्तके श्रीमोदिनः लोकतन्त्रीय आदर्शाणां कृते संघर्षस्य तेषां संरक्षणार्थं प्रचारार्थं च सः कथं जीवनं यावत् कार्यम् अकरोत् इति च सजीवतया चित्रितमस्ति। अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन ईरान देशस्य परमाणु केन्द्रस्य विनाशः न अभवदिति कथनं निराकृतम्। सः प्रसारमाध्यमानां सूचनाः निराकुर्वन् निन्दयन् च उक्तवान् यत् ईरान देशस्य परमाणु स्थलानि पूर्णतया नष्टानि सन्तीति। वाणिज्य उद्योग मन्त्री पीयूष गोयलः देशस्य निर्यातं वर्धयितुं प्रमुखक्षेत्रेषु आत्मनिर्भरतायाः निर्यातस्पर्धायाश्च आवश्यकतेति विषये अवधानं दत्तवान्। सः अवदत् यत् देशः तानि क्षेत्राणि लक्ष्यीकरोतु यत्र भारतम् अन्यदेशानाम् अपेक्षया प्रतिस्पर्धात्मकरूपेण अग्रे अस्ति। उत्पादनसम्बद्ध प्रोत्साहन योजनायाः विषये समीक्षासभायां मन्त्रिणा एतदुक्तम्। रक्षामन्त्री राजनाथ सिंहः उक्तवान् यत् आपातकालस्य प्रवर्तनेन 50 वर्षपूर्वं भारतीय जनतन्त्रस्य कण्ठरोधस्य कुत्सितः प्रयासः कृतः इति। अद्य संविधान हत्या दिवसस्यावसरे सामाजिक प्रसारमाध्यमे श्रीसिंहः अवदत् यत् आपातकाले ये जनाः संघर्षं कृतवन्तः कष्टान् च प्राप्तवन्तः ते भारते लोकतन्त्रस्य जीवनाय महत्वपूर्णं योगदानं दत्तवन्तः इति। रक्षामन्त्री राजनाथ सिंहः अद्यारभ्य चीन देशस्य किंगदाव नगरे संघाई सहकार संघटनस्य रक्षामन्त्रिणाम् उच्चस्तरीय भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं करिष्यति। ओडिशा राज्ये अस्मिन् शुक्रवासरे पवित्र पुरी नगरे आरभमाणस्य विश्वप्रसिद्धस्य भगवतः जगन्नाथस्य रथयात्रायै सर्वाः सुरक्षाव्यवस्थाः अन्तिमानि सन्तीति राज्यपक्षतः सूचनास्ति इति वार्ताः।